श्री गणेशाय नमः। अथ श्री दश महाविद्या कवच विनियोगः। ओम अस्य श्री महाविद्या कवचस्य श्री सदाशिव ऋषिः उष्णिक्छन्दः श्री महाविद्या देवता सर्वसिद्धिप्राप्त्यर्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्री सदाशिव ऋषये नमः। शिरसि उष्णिक्छन्दसे नमः। मुखे श्री महाविद्या देवतायै नमः। हृदि सर्वसिद्धिप्राप्त्यर्थे पाठे विनियोगाय नमः। सर्वांगे मानसपूजना। ओम पृथिवी तत्वात्मकं गंधं श्री महाविद्या प्रीत्यर्थे समर्पयामि नमः। ओम हम आकाश तत्वात्मकं पुष्पं श्री महाविद्या प्रीत्यर्थे समर्पयामि नमः। ओम यम वायु तत्वात्मकं धूपं श्री महाविद्या प्रीत्यर्थे आघ्रापयामि नमः। ओम रम अग्नितत्वात्मकं दीपं श्री महाविद्या प्रीत्यर्थे दर्शयामि नमः। ओम वम जलतत्वात्मकं नैवेद्यं श्री महाविद्या प्रीत्यर्थे निवेदयामि नमः। ओम सम सर्वतत्वात्मकं ताम्बूलं श्री महाविद्या प्रीत्यर्थे निवेदयामि नमः। अथ कवच। ओम प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी। आग्नेयां षोडशी पातु याम्यां धूमावती स्वयं। नैरृत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे देवी श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी। त्रिपुरा भ्रूयुगे पातु सर्वाणि पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहू महाभुजा पातु कराङ्गुलिः सुरेश्वरी। पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी। उदरं पातु मे नित्यं महाविद्या महोदरी। उग्रतारा महादेवी जङ्घोरूपरि रक्षतु। गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसास्थिमज्जादीन् पातु देवी शवासना। महाभयेषु घोरेषु महाभयनिवारिणी। पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्य सिंहासनकृताश्रया। पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यत्स्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। अथ श्री दश महाविद्या स्तोत्रम्। श्री पार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो
श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षैकदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्ति साधनं मुक्तिसाधनं तव प्रसादात् देवेशि सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके कालो महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरौ वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्याम् आद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे
स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठाद्भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः श्रीदश महाविद्या देव्यार्पणमस्तु। अथ श्रीदश महाविद्या कवच विनियोगः। ॐ अस्य श्री महाविद्याकवचस्य श्री सदाशिवऋषिः उष्णिक्छन्दः श्री महाविद्यादेवता सर्वसिद्धिप्राप्त्यर्थे पाठे विनियोगः। ऋष्यादिन्यासः श्री सदाशिवऋषये नमः। शिरसि उष्णिक्छन्दसे नमः। मुखे श्री महाविद्यादेवतायै नमः। हृदि सर्वसिद्धिप्राप्त्यर्थे पाठे विनियोगाय नमः। सर्वाङ्गे मानसपूजना। ॐ पृथिवीतत्त्वात्मकं गन्धं श्रीमहाविद्याप्रीत्यर्थे समर्पयामि नमः। ॐ हम आकाशतत्त्वात्मकं पुष्पं श्रीमहाविद्याप्रीत्यर्थे समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीमहाविद्याप्रीत्यर्थे आघ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमहाविद्याप्रीत्यर्थे दर्शयामि नमः। ॐ वं जलतत्त्वात्मकं नैवेद्यं श्रीमहाविद्याप्रीत्यर्थे निवेदयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीमहाविद्याप्रीत्यर्थे निवेदयामि नमः। अथ कवच। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी आग्नेयां षोडशी पातु याम्यां धूमावती स्वयं नैररित्यां भैरवी पातु वारुण्यां भुवनेश्वरी वायव्यां सततं पातु छिन्नमस्ता महेश्वरी कौबेर्यां पातु मे देवी श्रीविद्याबगलामुखी ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी त्रिपुरा भ्रूयुगे पातु सर्वाणि पातु नासिकां चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा वाग्देवी वदनं पातु वक्षः पातु महेश्वरी बाहू महाभुजा पातु कराङ्गुलिः सुरेश्वरी पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी
उदरं पातु मे नित्यं महाविद्या महोदरी उग्रतारा महादेवी जङ्घोरूपरि रक्षतु गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी पादाङ्गुलीः सदा पातु भवानी त्रिदशेश्वरी रक्तमांसास्थिमज्जादीन् पातु देवी शवासना महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी भस्माचलगता दिव्य सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा रक्षाहीनं तु यत्स्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। अथ श्री दशमहाविद्या स्तोत्रम्। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षैकदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्ति साधनं मुक्तिसाधनं तव प्रसादात् देवेशि सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्शोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्याम् आद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां अबालगणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां अनित्यां गुणवर्जितां
सगुणां निर्गुणां ध्येयम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठाद्भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः श्रीदश महाविद्या देव्यार्पणमस्तु। अथ श्री दश महाविद्या कवच विनियोगः। ओम अस्य श्री महाविद्या कवचस्य श्री सदाशिव ऋषिः उष्णिक्छन्दः श्री महाविद्या देवता सर्वसिद्धिप्राप्त्यर्थे पाठे विनियोगः। ऋष्यादिन्यासः श्री सदाशिव ऋषये नमः। शिरसि उष्णिक्छन्दसे नमः। मुखे श्री महाविद्या देवतायै नमः। हृदि सर्वसिद्धिप्राप्त्यर्थे पाठे विनियोगाय नमः। सर्वांगे मानसपूजना। ओम पृथिवी तत्वात्मकं गन्धं श्री महाविद्या प्रीत्यर्थे समर्पयामि नमः। ओम हम आकाश तत्वात्मकं पुष्पं श्री महाविद्या प्रीत्यर्थे समर्पयामि नमः। ओम यम वायु तत्वात्मकं धूपं श्री महाविद्या प्रीत्यर्थे आघ्रापयामि नमः। ओम रम अग्नि तत्वात्मकं दीपं श्री महाविद्या प्रीत्यर्थे दर्शयामि नमः। ओम वम जल तत्वात्मकं नैवेद्यं श्री महाविद्या प्रीत्यर्थे निवेदयामि नमः। ओम सम सर्वतत्वात्मकं ताम्बूलं श्री महाविद्या प्रीत्यर्थे निवेदयामि नमः। अथ कवच। ओम प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी आग्नेयां षोडशी पातु याम्यां धूमावती स्वयं नैररित्यां भैरवी पातु वारुण्यां भुवनेश्वरी वायव्यां सततं पातु
छिन्नमस्ता महेश्वरी कौबेर्यां पातु मे देवी श्रीविद्याबगलामुखी ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी त्रिपुरा भ्रूयुगे पातु सर्वाणि पातु नासिकां चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा वाग्देवी वदनं पातु वक्षः पातु महेश्वरी बाहू महाभुजा पातु कराङ्गुलिः सुरेश्वरी पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी उदरं पातु मे नित्यं महाविद्या महोदरी उग्रतारा महादेवी जङ्घोरूपरि रक्षतु गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी रक्तमांसास्थिमज्जादीन् पातु देवी शवासना महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी भस्माचलगता दिव्य सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा रक्षाहीनं तु यत्स्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। अथ श्री दशमहाविद्या स्तोत्रम्। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षैकदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्ति साधनं मुक्तिसाधनं तव प्रसादात् देवेशि सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्शोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं
उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठाद्भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः श्रीदश महाविद्या देव्यार्पणमस्तु। अथ श्री दश महाविद्या कवच विनियोगः। ओम अस्य श्री महाविद्या कवचस्य श्री सदाशिव ऋषिः उष्णिक्छन्दः श्री महाविद्या देवता सर्वसिद्धिप्राप्त्यर्थे पाठे विनियोगः। ऋष्यादिन्यासः श्री सदाशिव ऋषये नमः। शिरसि उष्णिक्छन्दसे नमः। मुखे श्री महाविद्या देवतायै नमः। हृदि सर्वसिद्धिप्राप्त्यर्थे पाठे विनियोगाय नमः। सर्वांगे मानसपूजना। ओम
पृथिवीतत्त्वात्मकं गन्धं श्रीमहाविद्याप्रीत्यर्थे समर्पयामि नमः। ॐ हम आकाशतत्त्वात्मकं पुष्पं श्रीमहाविद्याप्रीत्यर्थे समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीमहाविद्याप्रीत्यर्थे आघ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमहाविद्याप्रीत्यर्थे दर्शयामि नमः। ॐ वं जलतत्त्वात्मकं नैवेद्यं श्रीमहाविद्याप्रीत्यर्थे निवेदयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीमहाविद्याप्रीत्यर्थे निवेदयामि नमः। अथ कवचम्। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी। आग्नेयां षोडशी पातु यां यां धूमावती स्वयं। नैरृत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे देवी श्रीविद्याबगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी। त्रिपुरा भ्रूयुगे पातु सर्वाणि पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहू महाभुजा पातु कराङ्गुलिः सुरेश्वरी। पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी। उदरं पातु मे नित्यं महाविद्या महोदरी। उग्रतारा महादेवी जङ्घोरूपरि रक्षतु। गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसास्थिमज्जादीन् पातु देवी शवासना। महाभयेषु घोरेषु महाभयनिवारिणी। पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्य सिंहासनकृताश्रया। पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यत्स्थानं कवचेनापि वर्जितं। तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। अथ श्री दशमहाविद्या स्तोत्रम्। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो। श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत्। इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो। कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं। मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षैकदायकं। श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं। मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं। श्मशानसाधनं योनि साधनं ब्रह्मसाधनं।
क्रियासाधनकं भक्ति साधनं मुक्तिसाधनं तव प्रसादात् देवेशि सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके कालो महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरौ वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्याम् आद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी
स्तवपाठाद्भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमावती तथा बगला सिद्धविद्या च मातंगी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः। श्री दश महाविद्या देव्यार्पणमस्तु। अथ श्री दश महाविद्या कवच विनियोगः। ओम अस्य श्री महाविद्या कवचस्य श्री सदाशिव ऋषिः उष्णिक्छन्दः श्री महाविद्या देवता सर्वसिद्धिप्राप्त्यर्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्री सदाशिव ऋषये नमः। शिरसि उष्णिक्छन्दसे नमः। मुखे श्री महाविद्या देवतायै नमः। हृदि सर्वसिद्धिप्राप्त्यर्थे पाठे विनियोगाय नमः। सर्वांगे मानसपूजना। ओम पृथिवी तत्वात्मकं गंधं श्री महाविद्या प्रीत्यर्थे समर्पयामि नमः। ओम हम आकाश तत्वात्मकं पुष्पं श्री महाविद्या प्रीत्यर्थे समर्पयामि नमः। ओम यम वायु तत्वात्मकं धूपं श्री महाविद्या प्रीत्यर्थे आघ्रापयामि नमः। ओम रम अग्नि तत्वात्मकं दीपं श्री महाविद्या प्रीत्यर्थे दर्शयामि नमः। ओम वम जल तत्वात्मकं नैवेद्यं श्री महाविद्या प्रीत्यर्थे निवेदयामि नमः। ओम सम सर्वतत्वात्मकं ताम्बूलं श्री महाविद्या प्रीत्यर्थे निवेदयामि नमः। अथ कवच। ओम प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी आग्नेयां षोडशी पातु याम्यां धूमावती स्वयं नैररित्यां भैरवी पातु वारुण्यां भुवनेश्वरी वायव्यां सततं पातु छिन्नमस्ता महेश्वरी कौबेर्यां पातु मे देवी श्रीविद्या बगलामुखी ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी ऊर्ध्वं रक्षतु मे विद्या मातंगी पीठवासिनी सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी त्रिपुरा भ्रूयुगे पातु सर्वाणि पातु नासिकां चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा वाग्देवी वदनं पातु वक्षः पातु महेश्वरी बाहू महाभुजा पातु करांगुलिः सुरेश्वरी पृष्ठतः पातु भीमास्या कट्यां देवी दिगंबरी उदरं पातु मे नित्यं महाविद्या महोदरी उग्रतारा महादेवी जंघोरूपरि रक्षतु गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी पादांगुलिः सदा पातु भवानी त्रिदशेश्वरी रक्तमांसास्थिमज्जादीन् पातु देवी शवासना महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी भस्माचलगता दिव्य सिंहासनकृताश्रया पातु श्रीकालिका देवी
सर्वोत्पातेषु सर्वदा रक्षाहीनं तु यत्स्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। अथ श्री दशमहाविद्या स्तोत्रम्। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षैकदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्ति साधनं मुक्तिसाधनं तव प्रसादात् देवेशि सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके कालो महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरौ वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्याम् आद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबालगणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास
प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठाद्भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमावती तथा बगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धविद्याः प्रकीर्तिताः श्री 10 महाविद्या देव्यार्पणमस्तु।